वसुदेवं सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरु। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः। एवं सततयुक्ताये भक्तस्तं पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। मय्यवेश्य मनो इमं नित्ययुक्ता उपासते श्रद्धया परयोपितास्ते मे युक्ता तमा मतः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्तं च कूटस्थमचलं ध्रुवं सन्नियमेन्द्रियग्रामं सर्वत्र समबुद्धया ते प्राप्नुवन्ति मामेव सर्वभूतहिते रता। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अननेनैव योगेन मां ध्यायन्त उपासते तेषामहं समोद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यवेशितचेतसं मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशय। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथैतदप्यशक्तोऽसि कर्तुं मद्यागमाश्रितः सर्वकर्मफलत्यागं तत्क्षत् कुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानध्यानं यशिष्यति ध्यानकर्म फलत्यागस्त्यागच्छन्तिरनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्री करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चय मय्यर्पिता मनोर्बुद्धिर्यो मद्भक्तः स मे प्रियः। यस्मान्नो द्विजते लोको लोको नो द्विजते च यः हर्षमर्षभयोद्वेगैर्मुक्तये स च मे प्रियः। अनपेक्षः शुचिर्दक्ष उदासीनो गतयथ सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः। यो न हृष्यति न द्वेष्टि न शोचन्ति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः। समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो यो न केनचित् अनिकेतः स्थिरमतिः भक्तिमान् मे प्रियो नरः। ये तु धर्मामृतमिदं यथोक्तं पर्युपासति सदधाना मत्परमा भक्तस्तेतीव मे प्रियः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। ओगेशं सच्चिदानन्दं वासुदेवं व्रजप्रियं
धर्मसंस्थापकं वीर्यं कृष्णं वन्दे जगद्गुरु कृष्णं वन्दे जगद्गुरु।